प्रीत्या दैत्यस्तवतनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचितरचेन्नञ्जलिं सञ्जगाद मत्तः किं तेषमभिलषितं विप्रसूनोऽवदत्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्यकारुण्यपूर्णोऽपि अश्वत्थेकं शमयितुमनादैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि सत्वं सर्वं देहि तु ते नगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणुकिममुनेत्यारपत्वां सदप्यन् यस्माद्दर्पात् त्रिपदपरिपूर्त्य क्षमक्षेपवादान् बन्धं चासावगमतदः कोऽपि गाढोपशान्त्यै पादत्रय्या यजनमुदितोऽविष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद्भवते दातुकामेधतोऽयं दैत्याचार्यस्तव खलु प्रख्यातन्न परिणात्तं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमतिवदन् काव्यसप्तोऽपि दैत्यः विन्ध्यावर्यार्यदैतया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकर्मपि सप्रार्पयत्तोयपूर्वम् निस्सन्देहं जितिकुलपतो त्वय्यशेषार्पणं तत् यातन्वानेमुचुर्षय सामरा पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैर्गदवतीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो ये रहितपुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् शुभोननुते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्यत्यास्त्वनुमतिकृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैः शृङ्गता भङ्गमापन् कालात्मायं वसति पुरतोऽद्यद्वशात् प्राज्ञता स्मः किं वो युद्धैरिति बलिगिरातेऽथ पातालमापुः पाशैर्बद्धं पतकपतिना दैत्यमुञ्चैरवादीः तार्कीकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्यप्रलय भगवन्नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वाम् दर्पोच्छित्यैर्विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तुतिविजये वासवत्वं च पश्चात् मत्सायुजं भजत पुररित्यन्वगृह्णा बलिं तं विप्रैः सन्तानितमखवर पाहि पातालयेश।